सूर्यदेव का 4 श्रेष्ठ मंत्र अपने जीवन में एक बार भी सुन लिया तो आपके दुश्मनों को पानी भी नसीब नहीं होगा, क्योंकि पानी नसीब होना सौभाग्य की बात है भक्तों। चाहे जीवन जीते समय या फिर जीवन का अंत होते समय पानी नसीब होना, सबसे महत्वपूर्ण बात यह है कि पानी भी नसीब उन्हीं को होता है जो अपने जीवन काल में सही कर्म करते हैं। शास्त्रों के अनुसार जब किसी व्यक्ति के जीवन का अंत समय होने लगता है तो उन्हें पानी पिलाकर यमराज के साथ अंतिम विदाई की जाती है। जिस व्यक्ति के प्राण निकलते समय थोड़ा सा भी जल पीला दिया जाता है तो उन्हें स्वर्ग की प्राप्ति होती है, इसलिए मृत्यु के समय पानी पिलाया जाता है। लेकिन जो व्यक्ति अपने जीवन को पाप कर्मों में लिप्त रखा हो, जो हमेशा अपना बल प्रयोग वैसे व्यक्तियों पर किया हो जो निर्बल असहाय हो, बेईमानी शैतानी करके धन अर्जित करने वाले दुष्ट विचारधारा वाले लोगों को वास्तविक में पानी नसीब नहीं होता है भक्तों। अगर आप भी किसी ऐसे दुष्ट शत्रु द्वारा दी गई प्रताड़ना से दुखी हैं जो आपका जीना मुश्किल कर दिया है, बिना कसूर आपको तकलीफ देने का कार्य करता है, तो सूर्यदेव के इन मंत्रों का उच्चारण पाठ सुनते समय इतना जरूर करें भक्तों। भगवान सूर्यदेव का ध्यान करते हुए शत्रुओं से मुक्ति और जीवन को खुशहाल रखने की विनती सूर्यदेव से करते हुए संख्या के अनुसार मंत्र उच्चारण पाठ को पूरा 108 बार जरूर सुने भक्तों। मंत्र उच्चारण पाठ खत्म होते ही आपका शत्रु अपने कर्मों का फल भुगतने लगेगा और आपकी सभी मनोकामनाओं की पूर्ति होने लगेगी, क्योंकि ये भगवान सूर्यदेव का बहुत ही चमत्कारी और श्रेष्ठ मंत्र है। सच्ची श्रद्धा भाव से पूरा श्रवण करें। ॐ आकृष्णेन रजसा वर्तमानो निवेशयन्नमृतं मर्त्यं च हिरण्येन सविता रथेन देवो याति भुवनानि पशयन्। ॐ घृणिः सूर्याय नमः। ॐ ह्रां ह्रीं ह्रौं सः सूर्याय सहस्रकिरणाय नमः। शत्रुनाशाय ॐ ह्रीं ह्रीं सूर्याय नमः। ॐ आकृष्णेन रजसा वर्तमानो निवेशयन्नमृतं मर्त्यं च हिरण्येन सविता रथेन देवो याति भुवनानि पशयन्। ॐ घृणिः सूर्याय नमः। ॐ ह्रां ह्रीं ह्रौं सः सूर्याय सहस्रकिरणाय नमः। शत्रुनाशाय ॐ ह्रीं ह्रीं सूर्याय नमः। ॐ आकृष्णेन रजसा वर्तमानो निवेशयन्नमृतं मर्त्यं च हिरण्येन सविता रथेन देवो याति भुवनानि पशयन्। ॐ घृणिः सूर्याय नमः। ॐ ह्रां ह्रीं ह्रौं सः सूर्याय सहस्रकिरणाय नमः। शत्रुनाशाय ॐ ह्रीं ह्रीं सूर्याय नमः। ॐ आकृष्णेन रजसा वर्तमानो निवेशयन्नमृतं मर्त्यं च हिरण्येन सविता रथेन देवो याति भुवनानि पशयन्। ॐ घृणिः सूर्याय नमः। ॐ ह्रां ह्रीं ह्रौं सः सूर्याय सहस्रकिरणाय नमः। शत्रुनाशाय ॐ ह्रीं ह्रीं सूर्याय नमः। ॐ आकृष्णेन रजसा वर्तमानो निवेशयन्नमृतं मर्त्यं च हिरण्येन सविता रथेन देवो याति भुवनानि पशयन्। ॐ घृणिः सूर्याय नमः। ॐ ह्रां ह्रीं ह्रौं सः सूर्याय सहस्रकिरणाय नमः। शत्रुनाशाय ॐ ह्रीं ह्रीं सूर्याय नमः। ॐ आकृष्णेन रजसा वर्तमानो निवेशयन्नमृतं मर्त्यं च हिरण्येन सविता रथेन देवो याति भुवनानि पशयन्। ॐ घृणिः सूर्याय नमः। ॐ ह्रां ह्रीं ह्रौं सः सूर्याय सहस्रकिरणाय नमः। शत्रुनाशाय ॐ ह्रीं ह्रीं सूर्याय नमः।
ॐ आकृष्णेन रजसा वर्तमानो निवेशयन्नामृतं मर्त्यं च हिरण्येन सविता रथेन देवो याति भुवनानि पशयन् ॐ घृणिः सूर्याय नमः ॐ ह्रां ह्रीं ह्रौं सः सूर्याय सहस्रकिरणाय नमः शत्रुनाशाय ॐ ह्रीं ह्रीं सूर्याय नमः ॐ आकृष्णेन रजसा वर्तमानो निवेशयन्नामृतं मर्त्यं च हिरण्येन सविता रथेन देवो याति भुवनानि पशयन् ॐ घृणिः सूर्याय नमः ॐ ह्रां ह्रीं ह्रौं सः सूर्याय सहस्रकिरणाय नमः शत्रुनाशाय ॐ ह्रीं ह्रीं सूर्याय नमः ॐ आकृष्णेन रजसा वर्तमानो निवेशयन्नामृतं मर्त्यं च हिरण्येन सविता रथेन देवो याति भुवनानि पशयन् ॐ घृणिः सूर्याय नमः ॐ ह्रां ह्रीं ह्रौं सः सूर्याय सहस्रकिरणाय नमः शत्रुनाशाय ॐ ह्रीं ह्रीं सूर्याय नमः ॐ आकृष्णेन रजसा वर्तमानो निवेशयन्नामृतं मर्त्यं च हिरण्येन सविता रथेन देवो याति भुवनानि पशयन् ॐ घृणिः सूर्याय नमः ॐ ह्रां ह्रीं ह्रौं सः सूर्याय सहस्रकिरणाय नमः शत्रुनाशाय ॐ ह्रीं ह्रीं सूर्याय नमः ॐ आकृष्णेन रजसा वर्तमानो निवेशयन्नामृतं मर्त्यं च हिरण्येन सविता रथेन देवो याति भुवनानि पशयन् ॐ घृणिः सूर्याय नमः ॐ ह्रां ह्रीं ह्रौं सः सूर्याय सहस्रकिरणाय नमः शत्रुनाशाय ॐ ह्रीं ह्रीं सूर्याय नमः ॐ आकृष्णेन रजसा वर्तमानो निवेशयन्नामृतं मर्त्यं च हिरण्येन सविता रथेन देवो याति भुवनानि पशयन् ॐ घृणिः सूर्याय नमः ॐ ह्रां ह्रीं ह्रौं सः सूर्याय सहस्रकिरणाय नमः शत्रुनाशाय ॐ ह्रीं ह्रीं सूर्याय नमः ॐ आकृष्णेन रजसा वर्तमानो निवेशयन्नामृतं मर्त्यं च हिरण्येन सविता रथेन देवो याति भुवनानि पशयन् ॐ घृणिः सूर्याय नमः ॐ ह्रां ह्रीं ह्रौं सः सूर्याय सहस्रकिरणाय नमः शत्रुनाशाय ॐ ह्रीं ह्रीं सूर्याय नमः ॐ आकृष्णेन रजसा वर्तमानो निवेशयन्नामृतं मर्त्यं च हिरण्येन सविता रथेन देवो याति भुवनानि पशयन् ॐ घृणिः सूर्याय नमः ॐ ह्रां ह्रीं ह्रौं सः सूर्याय सहस्रकिरणाय नमः शत्रुनाशाय ॐ ह्रीं ह्रीं सूर्याय नमः ॐ आकृष्णेन रजसा वर्तमानो निवेशयन्नामृतं मर्त्यं च हिरण्येन सविता रथेन देवो याति भुवनानि पशयन् ॐ घृणिः सूर्याय नमः ॐ ह्रां ह्रीं ह्रौं सः सूर्याय सहस्रकिरणाय नमः शत्रुनाशाय ॐ ह्रीं ह्रीं सूर्याय नमः
ॐ आकृष्णेन रजसा वर्तमानो निवेशयन्नामृतं मर्त्यं च हिरण्येन सविता रथेन देवो याति भुवनानि पशयन् ॐ घृणिः सूर्याय नमः ॐ ह्रां ह्रीं ह्रौं सः सूर्याय सहस्रकिरणाय नमः शत्रुनाशाय ॐ ह्रीं ह्रीं सूर्याय नमः ॐ आकृष्णेन रजसा वर्तमानो निवेशयन्नामृतं मर्त्यं च हिरण्येन सविता रथेन देवो याति भुवनानि पशयन् ॐ घृणिः सूर्याय नमः ॐ ह्रां ह्रीं ह्रौं सः सूर्याय सहस्रकिरणाय नमः शत्रुनाशाय ॐ ह्रीं ह्रीं सूर्याय नमः ॐ आकृष्णेन रजसा वर्तमानो निवेशयन्नामृतं मर्त्यं च हिरण्येन सविता रथेन देवो याति भुवनानि पशयन् ॐ घृणिः सूर्याय नमः ॐ ह्रां ह्रीं ह्रौं सः सूर्याय सहस्रकिरणाय नमः शत्रुनाशाय ॐ ह्रीं ह्रीं सूर्याय नमः ॐ आकृष्णेन रजसा वर्तमानो निवेशयन्नामृतं मर्त्यं च हिरण्येन सविता रथेन देवो याति भुवनानि पशयन् ॐ घृणिः सूर्याय नमः ॐ ह्रां ह्रीं ह्रौं सः सूर्याय सहस्रकिरणाय नमः शत्रुनाशाय ॐ ह्रीं ह्रीं सूर्याय नमः ॐ आकृष्णेन रजसा वर्तमानो निवेशयन्नामृतं मर्त्यं च हिरण्येन सविता रथेन देवो याति भुवनानि पशयन् ॐ घृणिः सूर्याय नमः ॐ ह्रां ह्रीं ह्रौं सः सूर्याय सहस्रकिरणाय नमः शत्रुनाशाय ॐ ह्रीं ह्रीं सूर्याय नमः ॐ आकृष्णेन रजसा वर्तमानो निवेशयन्नामृतं मर्त्यं च हिरण्येन सविता रथेन देवो याति भुवनानि पशयन् ॐ घृणिः सूर्याय नमः ॐ ह्रां ह्रीं ह्रौं सः सूर्याय सहस्रकिरणाय नमः शत्रुनाशाय ॐ ह्रीं ह्रीं सूर्याय नमः ॐ आकृष्णेन रजसा वर्तमानो निवेशयन्नामृतं मर्त्यं च हिरण्येन सविता रथेन देवो याति भुवनानि पशयन् ॐ घृणिः सूर्याय नमः ॐ ह्रां ह्रीं ह्रौं सः सूर्याय सहस्रकिरणाय नमः शत्रुनाशाय ॐ ह्रीं ह्रीं सूर्याय नमः ॐ आकृष्णेन रजसा वर्तमानो निवेशयन्नामृतं मर्त्यं च हिरण्येन सविता रथेन देवो याति भुवनानि पशयन् ॐ घृणिः सूर्याय नमः ॐ ह्रां ह्रीं ह्रौं सः सूर्याय सहस्रकिरणाय नमः शत्रुनाशाय ॐ ह्रीं ह्रीं सूर्याय नमः ॐ आकृष्णेन रजसा वर्तमानो निवेशयन्नामृतं मर्त्यं च हिरण्येन सविता रथेन देवो याति भुवनानि पशयन् ॐ घृणिः सूर्याय नमः ॐ ह्रां ह्रीं ह्रौं सः सूर्याय सहस्रकिरणाय नमः शत्रुनाशाय ॐ ह्रीं ह्रीं सूर्याय नमः ॐ आकृष्णेन रजसा वर्तमानो निवेशयन्नामृतं मर्त्यं च हिरण्येन सविता रथेन देवो याति भुवनानि पशयन् ॐ घृणिः सूर्याय नमः ॐ
ह्रां ह्रीं ह्रौं सः सूर्याय सहस्रकिरणाय नमः शत्रुनाशाय ॐ ह्रीं ह्रीं सूर्याय नमः ॐ आकृष्णेन रजसा वर्तमानो निवेशयन्नामृतं मर्त्यं च हिरण्येन सविता रथेन देवो याति भुवनानि पशयन् ॐ घृणिः सूर्याय नमः ॐ ह्रां ह्रीं ह्रौं सः सूर्याय सहस्रकिरणाय नमः शत्रुनाशाय ॐ ह्रीं ह्रीं सूर्याय नमः ॐ आकृष्णेन रजसा वर्तमानो निवेशयन्नामृतं मर्त्यं च हिरण्येन सविता रथेन देवो याति भुवनानि पशयन् ॐ घृणिः सूर्याय नमः ॐ ह्रां ह्रीं ह्रौं सः सूर्याय सहस्रकिरणाय नमः शत्रुनाशाय ॐ ह्रीं ह्रीं सूर्याय नमः ॐ आकृष्णेन रजसा वर्तमानो निवेशयन्नामृतं मर्त्यं च हिरण्येन सविता रथेन देवो याति भुवनानि पशयन् ॐ घृणिः सूर्याय नमः ॐ ह्रां ह्रीं ह्रौं सः सूर्याय सहस्रकिरणाय नमः शत्रुनाशाय ॐ ह्रीं ह्रीं सूर्याय नमः ॐ आकृष्णेन रजसा वर्तमानो निवेशयन्नामृतं मर्त्यं च हिरण्येन सविता रथेन देवो याति भुवनानि पशयन् ॐ घृणिः सूर्याय नमः ॐ ह्रां ह्रीं ह्रौं सः सूर्याय सहस्रकिरणाय नमः शत्रुनाशाय ॐ ह्रीं ह्रीं सूर्याय नमः ॐ आकृष्णेन रजसा वर्तमानो निवेशयन्नामृतं मर्त्यं च हिरण्येन सविता रथेन देवो याति भुवनानि पशयन् ॐ घृणिः सूर्याय नमः ॐ ह्रां ह्रीं ह्रौं सः सूर्याय सहस्रकिरणाय नमः शत्रुनाशाय ॐ ह्रीं ह्रीं सूर्याय नमः ॐ आकृष्णेन रजसा वर्तमानो निवेशयन्नामृतं मर्त्यं च हिरण्येन सविता रथेन देवो याति भुवनानि पशयन् ॐ घृणिः सूर्याय नमः ॐ ह्रां ह्रीं ह्रौं सः सूर्याय सहस्रकिरणाय नमः शत्रुनाशाय ॐ ह्रीं ह्रीं सूर्याय नमः ॐ आकृष्णेन रजसा वर्तमानो निवेशयन्नामृतं मर्त्यं च हिरण्येन सविता रथेन देवो याति भुवनानि पशयन् ॐ घृणिः सूर्याय नमः ॐ ह्रां ह्रीं ह्रौं सः सूर्याय सहस्रकिरणाय नमः शत्रुनाशाय ॐ ह्रीं ह्रीं सूर्याय नमः ॐ आकृष्णेन रजसा वर्तमानो निवेशयन्नामृतं मर्त्यं च हिरण्येन सविता रथेन देवो याति भुवनानि पशयन् ॐ घृणिः सूर्याय नमः ॐ ह्रां ह्रीं ह्रौं सः सूर्याय सहस्रकिरणाय नमः शत्रुनाशाय ॐ ह्रीं ह्रीं सूर्याय नमः ॐ आकृष्णेन रजसा वर्तमानो निवेशयन्नामृतं मर्त्यं च हिरण्येन सविता रथेन देवो याति भुवनानि पशयन् ॐ घृणिः सूर्याय नमः ॐ ह्रां ह्रीं ह्रौं सः सूर्याय सहस्रकिरणाय नमः शत्रुनाशाय ॐ ह्रीं ह्रीं सूर्याय नमः
ॐ आकृष्णेन रजसा वर्तमानो निवेशयन्नामृतं मर्त्यं च हिरण्येन सविता रथेन देवो याति भुवनानि पशयन् ॐ घृणिः सूर्याय नमः ॐ ह्रां ह्रीं ह्रौं सः सूर्याय सहस्रकिरणाय नमः शत्रुनाशाय ॐ ह्रीं ह्रीं सूर्याय नमः ॐ आकृष्णेन रजसा वर्तमानो निवेशयन्नामृतं मर्त्यं च हिरण्येन सविता रथेन देवो याति भुवनानि पशयन् ॐ घृणिः सूर्याय नमः ॐ ह्रां ह्रीं ह्रौं सः सूर्याय सहस्रकिरणाय नमः शत्रुनाशाय ॐ ह्रीं ह्रीं सूर्याय नमः ॐ आकृष्णेन रजसा वर्तमानो निवेशयन्नामृतं मर्त्यं च हिरण्येन सविता रथेन देवो याति भुवनानि पशयन् ॐ घृणिः सूर्याय नमः ॐ ह्रां ह्रीं ह्रौं सः सूर्याय सहस्रकिरणाय नमः शत्रुनाशाय ॐ ह्रीं ह्रीं सूर्याय नमः ॐ आकृष्णेन रजसा वर्तमानो निवेशयन्नामृतं मर्त्यं च हिरण्येन सविता रथेन देवो याति भुवनानि पशयन् ॐ घृणिः सूर्याय नमः ॐ ह्रां ह्रीं ह्रौं सः सूर्याय सहस्रकिरणाय नमः शत्रुनाशाय ॐ ह्रीं ह्रीं सूर्याय नमः ॐ आकृष्णेन रजसा वर्तमानो निवेशयन्नामृतं मर्त्यं च हिरण्येन सविता रथेन देवो याति भुवनानि पशयन् ॐ घृणिः सूर्याय नमः ॐ ह्रां ह्रीं ह्रौं सः सूर्याय सहस्रकिरणाय नमः शत्रुनाशाय ॐ ह्रीं ह्रीं सूर्याय नमः ॐ आकृष्णेन रजसा वर्तमानो निवेशयन्नामृतं मर्त्यं च हिरण्येन सविता रथेन देवो याति भुवनानि पशयन् ॐ घृणिः सूर्याय नमः ॐ ह्रां ह्रीं ह्रौं सः सूर्याय सहस्रकिरणाय नमः शत्रुनाशाय ॐ ह्रीं ह्रीं सूर्याय नमः ॐ आकृष्णेन रजसा वर्तमानो निवेशयन्नामृतं मर्त्यं च हिरण्येन सविता रथेन देवो याति भुवनानि पशयन् ॐ घृणिः सूर्याय नमः ॐ ह्रां ह्रीं ह्रौं सः सूर्याय सहस्रकिरणाय नमः शत्रुनाशाय ॐ ह्रीं ह्रीं सूर्याय नमः ॐ आकृष्णेन रजसा वर्तमानो निवेशयन्नामृतं मर्त्यं च हिरण्येन सविता रथेन देवो याति भुवनानि पशयन् ॐ घृणिः सूर्याय नमः ॐ ह्रां ह्रीं ह्रौं सः सूर्याय सहस्रकिरणाय नमः शत्रुनाशाय ॐ ह्रीं ह्रीं सूर्याय नमः ॐ आकृष्णेन रजसा वर्तमानो निवेशयन्नामृतं मर्त्यं च हिरण्येन सविता रथेन देवो याति भुवनानि पशयन् ॐ घृणिः सूर्याय नमः ॐ ह्रां ह्रीं ह्रौं सः सूर्याय सहस्रकिरणाय नमः शत्रुनाशाय ॐ ह्रीं ह्रीं सूर्याय नमः
ॐ आकृष्णेन रजसा वर्तमानो निवेशयन्नामृतं मर्त्यं च हिरण्येन सविता रथेन देवो याति भुवनानि पशयन् ॐ घृणिः सूर्याय नमः ॐ ह्रां ह्रीं ह्रौं सः सूर्याय सहस्रकिरणाय नमः शत्रुनाशाय ॐ ह्रीं ह्रीं सूर्याय नमः ॐ आकृष्णेन रजसा वर्तमानो निवेशयन्नामृतं मर्त्यं च हिरण्येन सविता रथेन देवो याति भुवनानि पशयन् ॐ घृणिः सूर्याय नमः ॐ ह्रां ह्रीं ह्रौं सः सूर्याय सहस्रकिरणाय नमः शत्रुनाशाय ॐ ह्रीं ह्रीं सूर्याय नमः ॐ आकृष्णेन रजसा वर्तमानो निवेशयन्नामृतं मर्त्यं च हिरण्येन सविता रथेन देवो याति भुवनानि पशयन् ॐ घृणिः सूर्याय नमः ॐ ह्रां ह्रीं ह्रौं सः सूर्याय सहस्रकिरणाय नमः शत्रुनाशाय ॐ ह्रीं ह्रीं सूर्याय नमः ॐ आकृष्णेन रजसा वर्तमानो निवेशयन्नामृतं मर्त्यं च हिरण्येन सविता रथेन देवो याति भुवनानि पशयन् ॐ घृणिः सूर्याय नमः ॐ ह्रां ह्रीं ह्रौं सः सूर्याय सहस्रकिरणाय नमः शत्रुनाशाय ॐ ह्रीं ह्रीं सूर्याय नमः ॐ आकृष्णेन रजसा वर्तमानो निवेशयन्नामृतं मर्त्यं च हिरण्येन सविता रथेन देवो याति भुवनानि पशयन् ॐ घृणिः सूर्याय नमः ॐ ह्रां ह्रीं ह्रौं सः सूर्याय सहस्रकिरणाय नमः शत्रुनाशाय ॐ ह्रीं ह्रीं सूर्याय नमः ॐ आकृष्णेन रजसा वर्तमानो निवेशयन्नामृतं मर्त्यं च हिरण्येन सविता रथेन देवो याति भुवनानि पशयन् ॐ घृणिः सूर्याय नमः ॐ ह्रां ह्रीं ह्रौं सः सूर्याय सहस्रकिरणाय नमः शत्रुनाशाय ॐ ह्रीं ह्रीं सूर्याय नमः ॐ आकृष्णेन रजसा वर्तमानो निवेशयन्नामृतं मर्त्यं च हिरण्येन सविता रथेन देवो याति भुवनानि पशयन् ॐ घृणिः सूर्याय नमः ॐ ह्रां ह्रीं ह्रौं सः सूर्याय सहस्रकिरणाय नमः शत्रुनाशाय ॐ ह्रीं ह्रीं सूर्याय नमः ॐ आकृष्णेन रजसा वर्तमानो निवेशयन्नामृतं मर्त्यं च हिरण्येन सविता रथेन देवो याति भुवनानि पशयन् ॐ घृणिः सूर्याय नमः ॐ ह्रां ह्रीं ह्रौं सः सूर्याय सहस्रकिरणाय नमः शत्रुनाशाय ॐ ह्रीं ह्रीं सूर्याय नमः ॐ आकृष्णेन रजसा वर्तमानो निवेशयन्नामृतं मर्त्यं च हिरण्येन सविता रथेन देवो याति भुवनानि पशयन् ॐ घृणिः सूर्याय नमः ॐ ह्रां ह्रीं ह्रौं सः सूर्याय सहस्रकिरणाय नमः शत्रुनाशाय ॐ ह्रीं ह्रीं सूर्याय नमः
ॐ आकृष्णेन रजसा वर्तमानो निवेशयन्नामृतं मर्त्यं च हिरण्येन सविता रथेन देवो याति भुवनानि पशयन् ॐ घृणिः सूर्याय नमः ॐ ह्रां ह्रीं ह्रौं सः सूर्याय सहस्रकिरणाय नमः शत्रुनाशाय ॐ ह्रीं ह्रीं सूर्याय नमः ॐ आकृष्णेन रजसा वर्तमानो निवेशयन्नामृतं मर्त्यं च हिरण्येन सविता रथेन देवो याति भुवनानि पशयन् ॐ घृणिः सूर्याय नमः ॐ ह्रां ह्रीं ह्रौं सः सूर्याय सहस्रकिरणाय नमः शत्रुनाशाय ॐ ह्रीं ह्रीं सूर्याय नमः ॐ आकृष्णेन रजसा वर्तमानो निवेशयन्नामृतं मर्त्यं च हिरण्येन सविता रथेन देवो याति भुवनानि पशयन् ॐ घृणिः सूर्याय नमः ॐ ह्रां ह्रीं ह्रौं सः सूर्याय सहस्रकिरणाय नमः शत्रुनाशाय ॐ ह्रीं ह्रीं सूर्याय नमः ॐ आकृष्णेन रजसा वर्तमानो निवेशयन्नामृतं मर्त्यं च हिरण्येन सविता रथेन देवो याति भुवनानि पशयन् ॐ घृणिः सूर्याय नमः ॐ ह्रां ह्रीं ह्रौं सः सूर्याय सहस्रकिरणाय नमः शत्रुनाशाय ॐ ह्रीं ह्रीं सूर्याय नमः ॐ आकृष्णेन रजसा वर्तमानो निवेशयन्नामृतं मर्त्यं च हिरण्येन सविता रथेन देवो याति भुवनानि पशयन् ॐ घृणिः सूर्याय नमः ॐ ह्रां ह्रीं ह्रौं सः सूर्याय सहस्रकिरणाय नमः शत्रुनाशाय ॐ ह्रीं ह्रीं सूर्याय नमः ॐ आकृष्णेन रजसा वर्तमानो निवेशयन्नामृतं मर्त्यं च हिरण्येन सविता रथेन देवो याति भुवनानि पशयन् ॐ घृणिः सूर्याय नमः ॐ ह्रां ह्रीं ह्रौं सः सूर्याय सहस्रकिरणाय नमः शत्रुनाशाय ॐ ह्रीं ह्रीं सूर्याय नमः ॐ आकृष्णेन रजसा वर्तमानो निवेशयन्नामृतं मर्त्यं च हिरण्येन सविता रथेन देवो याति भुवनानि पशयन् ॐ घृणिः सूर्याय नमः ॐ ह्रां ह्रीं ह्रौं सः सूर्याय सहस्रकिरणाय नमः शत्रुनाशाय ॐ ह्रीं ह्रीं सूर्याय नमः ॐ आकृष्णेन रजसा वर्तमानो निवेशयन्नामृतं मर्त्यं च हिरण्येन सविता रथेन देवो याति भुवनानि पशयन् ॐ घृणिः सूर्याय नमः ॐ ह्रां ह्रीं ह्रौं सः सूर्याय सहस्रकिरणाय नमः शत्रुनाशाय ॐ ह्रीं ह्रीं सूर्याय नमः ॐ आकृष्णेन रजसा वर्तमानो निवेशयन्नामृतं मर्त्यं च हिरण्येन सविता रथेन देवो याति भुवनानि पशयन् ॐ घृणिः सूर्याय नमः ॐ ह्रां ह्रीं ह्रौं सः सूर्याय सहस्रकिरणाय नमः शत्रुनाशाय ॐ ह्रीं ह्रीं सूर्याय नमः
ॐ आकृष्णेन रजसा वर्तमानो निवेशयन्नामृतं मर्त्यं च हिरण्येन सविता रथेन देवो याति भुवनानि पशयन् ॐ घृणिः सूर्याय नमः ॐ ह्रां ह्रीं ह्रौं सः सूर्याय सहस्रकिरणाय नमः शत्रुनाशाय ॐ ह्रीं ह्रीं सूर्याय नमः ॐ आकृष्णेन रजसा वर्तमानो निवेशयन्नामृतं मर्त्यं च हिरण्येन सविता रथेन देवो याति भुवनानि पशयन् ॐ घृणिः सूर्याय नमः ॐ ह्रां ह्रीं ह्रौं सः सूर्याय सहस्रकिरणाय नमः शत्रुनाशाय ॐ ह्रीं ह्रीं सूर्याय नमः ॐ आकृष्णेन रजसा वर्तमानो निवेशयन्नामृतं मर्त्यं च हिरण्येन सविता रथेन देवो याति भुवनानि पशयन् ॐ घृणिः सूर्याय नमः ॐ ह्रां ह्रीं ह्रौं सः सूर्याय सहस्रकिरणाय नमः शत्रुनाशाय ॐ ह्रीं ह्रीं सूर्याय नमः ॐ आकृष्णेन रजसा वर्तमानो निवेशयन्नामृतं मर्त्यं च हिरण्येन सविता रथेन देवो याति भुवनानि पशयन् ॐ घृणिः सूर्याय नमः ॐ ह्रां ह्रीं ह्रौं सः सूर्याय सहस्रकिरणाय नमः शत्रुनाशाय ॐ ह्रीं ह्रीं सूर्याय नमः ॐ आकृष्णेन रजसा वर्तमानो निवेशयन्नामृतं मर्त्यं च हिरण्येन सविता रथेन देवो याति भुवनानि पशयन् ॐ घृणिः सूर्याय नमः ॐ ह्रां ह्रीं ह्रौं सः सूर्याय सहस्रकिरणाय नमः शत्रुनाशाय ॐ ह्रीं ह्रीं सूर्याय नमः ॐ आकृष्णेन रजसा वर्तमानो निवेशयन्नामृतं मर्त्यं च हिरण्येन सविता रथेन देवो याति भुवनानि पशयन् ॐ घृणिः सूर्याय नमः ॐ ह्रां ह्रीं ह्रौं सः सूर्याय सहस्रकिरणाय नमः शत्रुनाशाय ॐ ह्रीं ह्रीं सूर्याय नमः ॐ आकृष्णेन रजसा वर्तमानो निवेशयन्नामृतं मर्त्यं च हिरण्येन सविता रथेन देवो याति भुवनानि पशयन् ॐ घृणिः सूर्याय नमः ॐ ह्रां ह्रीं ह्रौं सः सूर्याय सहस्रकिरणाय नमः शत्रुनाशाय ॐ ह्रीं ह्रीं सूर्याय नमः ॐ आकृष्णेन रजसा वर्तमानो निवेशयन्नामृतं मर्त्यं च हिरण्येन सविता रथेन देवो याति भुवनानि पशयन् ॐ घृणिः सूर्याय नमः ॐ ह्रां ह्रीं ह्रौं सः सूर्याय सहस्रकिरणाय नमः शत्रुनाशाय ॐ ह्रीं ह्रीं सूर्याय नमः ॐ आकृष्णेन रजसा वर्तमानो निवेशयन्नामृतं मर्त्यं च हिरण्येन सविता रथेन देवो याति भुवनानि पशयन् ॐ घृणिः सूर्याय नमः ॐ ह्रां ह्रीं ह्रौं सः सूर्याय सहस्रकिरणाय नमः शत्रुनाशाय ॐ ह्रीं ह्रीं सूर्याय नमः ॐ
कृष्णेन रजसा वर्तमानो निवेशयन्नामृतं मर्त्यं च हिरण्येन सविता रथेन देवो याति भुवनानि पशयन् ॐ घृणिः सूर्याय नमः ॐ ह्रां ह्रीं ह्रौं सः सूर्याय सहस्रकिरणाय नमः शत्रुनाशाय ॐ ह्रीं ह्रीं सूर्याय नमः ॐ कृष्णेन रजसा वर्तमानो निवेशयन्नामृतं मर्त्यं च हिरण्येन सविता रथेन देवो याति भुवनानि पशयन् ॐ घृणिः सूर्याय नमः ॐ ह्रां ह्रीं ह्रौं सः सूर्याय सहस्रकिरणाय नमः शत्रुनाशाय ॐ ह्रीं ह्रीं सूर्याय नमः ॐ कृष्णेन रजसा वर्तमानो निवेशयन्नामृतं मर्त्यं च हिरण्येन सविता रथेन देवो याति भुवनानि पशयन् ॐ घृणिः सूर्याय नमः ॐ ह्रां ह्रीं ह्रौं सः सूर्याय सहस्रकिरणाय नमः शत्रुनाशाय ॐ ह्रीं ह्रीं सूर्याय नमः ॐ कृष्णेन रजसा वर्तमानो निवेशयन्नामृतं मर्त्यं च हिरण्येन सविता रथेन देवो याति भुवनानि पशयन् ॐ घृणिः सूर्याय नमः ॐ ह्रां ह्रीं ह्रौं सः सूर्याय सहस्रकिरणाय नमः शत्रुनाशाय ॐ ह्रीं ह्रीं सूर्याय नमः ॐ कृष्णेन रजसा वर्तमानो निवेशयन्नामृतं मर्त्यं च हिरण्येन सविता रथेन देवो याति भुवनानि पशयन् ॐ घृणिः सूर्याय नमः ॐ ह्रां ह्रीं ह्रौं सः सूर्याय सहस्रकिरणाय नमः शत्रुनाशाय ॐ ह्रीं ह्रीं सूर्याय नमः ॐ कृष्णेन रजसा वर्तमानो निवेशयन्नामृतं मर्त्यं च हिरण्येन सविता रथेन देवो याति भुवनानि पशयन् ॐ घृणिः सूर्याय नमः ॐ ह्रां ह्रीं ह्रौं सः सूर्याय सहस्रकिरणाय नमः शत्रुनाशाय ॐ ह्रीं ह्रीं सूर्याय नमः ॐ कृष्णेन रजसा वर्तमानो निवेशयन्नामृतं मर्त्यं च हिरण्येन सविता रथेन देवो याति भुवनानि पशयन् ॐ घृणिः सूर्याय नमः ॐ ह्रां ह्रीं ह्रौं सः सूर्याय सहस्रकिरणाय नमः शत्रुनाशाय ॐ ह्रीं ह्रीं सूर्याय नमः ॐ कृष्णेन रजसा वर्तमानो निवेशयन्नामृतं मर्त्यं च हिरण्येन सविता रथेन देवो याति भुवनानि पशयन् ॐ घृणिः सूर्याय नमः ॐ ह्रां ह्रीं ह्रौं सः सूर्याय सहस्रकिरणाय नमः शत्रुनाशाय ॐ ह्रीं ह्रीं सूर्याय नमः ॐ कृष्णेन रजसा वर्तमानो निवेशयन्नामृतं मर्त्यं च हिरण्येन सविता रथेन देवो याति भुवनानि पशयन् ॐ घृणिः सूर्याय नमः ॐ ह्रां ह्रीं ह्रौं सः सूर्याय सहस्रकिरणाय नमः शत्रुनाशाय ॐ ह्रीं ह्रीं सूर्याय नमः
ॐ आकृष्णेन रजसा वर्तमानो निवेशयन्नामृतं मर्त्यं च हिरण्येन सविता रथेन देवो याति भुवनानि पशयन् ॐ घृणिः सूर्याय नमः ॐ ह्रां ह्रीं ह्रौं सः सूर्याय सहस्रकिरणाय नमः शत्रुनाशाय ॐ ह्रीं ह्रीं सूर्याय नमः ॐ आकृष्णेन रजसा वर्तमानो निवेशयन्नामृतं मर्त्यं च हिरण्येन सविता रथेन देवो याति भुवनानि पशयन् ॐ घृणिः सूर्याय नमः ॐ ह्रां ह्रीं ह्रौं सः सूर्याय सहस्रकिरणाय नमः शत्रुनाशाय ॐ ह्रीं ह्रीं सूर्याय नमः ॐ आकृष्णेन रजसा वर्तमानो निवेशयन्नामृतं मर्त्यं च हिरण्येन सविता रथेन देवो याति भुवनानि पशयन् ॐ घृणिः सूर्याय नमः ॐ ह्रां ह्रीं ह्रौं सः सूर्याय सहस्रकिरणाय नमः शत्रुनाशाय ॐ ह्रीं ह्रीं सूर्याय नमः ॐ आकृष्णेन रजसा वर्तमानो निवेशयन्नामृतं मर्त्यं च हिरण्येन सविता रथेन देवो याति भुवनानि पशयन् ॐ घृणिः सूर्याय नमः ॐ ह्रां ह्रीं ह्रौं सः सूर्याय सहस्रकिरणाय नमः शत्रुनाशाय ॐ ह्रीं ह्रीं सूर्याय नमः ॐ आकृष्णेन रजसा वर्तमानो निवेशयन्नामृतं मर्त्यं च हिरण्येन सविता रथेन देवो याति भुवनानि पशयन् ॐ घृणिः सूर्याय नमः ॐ ह्रां ह्रीं ह्रौं सः सूर्याय सहस्रकिरणाय नमः शत्रुनाशाय ॐ ह्रीं ह्रीं सूर्याय नमः ॐ आकृष्णेन रजसा वर्तमानो निवेशयन्नामृतं मर्त्यं च हिरण्येन सविता रथेन देवो याति भुवनानि पशयन् ॐ घृणिः सूर्याय नमः ॐ ह्रां ह्रीं ह्रौं सः सूर्याय सहस्रकिरणाय नमः शत्रुनाशाय ॐ ह्रीं ह्रीं सूर्याय नमः ॐ आकृष्णेन रजसा वर्तमानो निवेशयन्नामृतं मर्त्यं च हिरण्येन सविता रथेन देवो याति भुवनानि पशयन् ॐ घृणिः सूर्याय नमः ॐ ह्रां ह्रीं ह्रौं सः सूर्याय सहस्रकिरणाय नमः शत्रुनाशाय ॐ ह्रीं ह्रीं सूर्याय नमः ॐ आकृष्णेन रजसा वर्तमानो निवेशयन्नामृतं मर्त्यं च हिरण्येन सविता रथेन देवो याति भुवनानि पशयन् ॐ घृणिः सूर्याय नमः ॐ ह्रां ह्रीं ह्रौं सः सूर्याय सहस्रकिरणाय नमः शत्रुनाशाय ॐ ह्रीं ह्रीं सूर्याय नमः ॐ आकृष्णेन रजसा वर्तमानो निवेशयन्नामृतं मर्त्यं च हिरण्येन सविता रथेन देवो याति भुवनानि पशयन् ॐ घृणिः सूर्याय नमः ॐ ह्रां ह्रीं ह्रौं सः सूर्याय सहस्रकिरणाय नमः शत्रुनाशाय ॐ ह्रीं ह्रीं सूर्याय नमः ॐ
कृष्णेन रजसा वर्तमानो निवेशयन्नामृतं मर्त्यं च हिरण्येन सविता रथेन देवो याति भुवनानि पशयन् ॐ घृणिः सूर्याय नमः ॐ ह्रां ह्रीं ह्रौं सः सूर्याय सहस्रकिरणाय नमः शत्रुनाशाय ॐ ह्रीं ह्रीं सूर्याय नमः ॐ कृष्णेन रजसा वर्तमानो निवेशयन्नामृतं मर्त्यं च हिरण्येन सविता रथेन देवो याति भुवनानि पशयन् ॐ घृणिः सूर्याय नमः ॐ ह्रां ह्रीं ह्रौं सः सूर्याय सहस्रकिरणाय नमः शत्रुनाशाय ॐ ह्रीं ह्रीं सूर्याय नमः ॐ कृष्णेन रजसा वर्तमानो निवेशयन्नामृतं मर्त्यं च हिरण्येन सविता रथेन देवो याति भुवनानि पशयन् ॐ घृणिः सूर्याय नमः ॐ ह्रां ह्रीं ह्रौं सः सूर्याय सहस्रकिरणाय नमः शत्रुनाशाय ॐ ह्रीं ह्रीं सूर्याय नमः ॐ कृष्णेन रजसा वर्तमानो निवेशयन्नामृतं मर्त्यं च हिरण्येन सविता रथेन देवो याति भुवनानि पशयन् ॐ घृणिः सूर्याय नमः ॐ ह्रां ह्रीं ह्रौं सः सूर्याय सहस्रकिरणाय नमः शत्रुनाशाय ॐ ह्रीं ह्रीं सूर्याय नमः ॐ कृष्णेन रजसा वर्तमानो निवेशयन्नामृतं मर्त्यं च हिरण्येन सविता रथेन देवो याति भुवनानि पशयन् ॐ घृणिः सूर्याय नमः ॐ ह्रां ह्रीं ह्रौं सः सूर्याय सहस्रकिरणाय नमः शत्रुनाशाय ॐ ह्रीं ह्रीं सूर्याय नमः ॐ कृष्णेन रजसा वर्तमानो निवेशयन्नामृतं मर्त्यं च हिरण्येन सविता रथेन देवो याति भुवनानि पशयन् ॐ घृणिः सूर्याय नमः ॐ ह्रां ह्रीं ह्रौं सः सूर्याय सहस्रकिरणाय नमः शत्रुनाशाय ॐ ह्रीं ह्रीं सूर्याय नमः ॐ कृष्णेन रजसा वर्तमानो निवेशयन्नामृतं मर्त्यं च हिरण्येन सविता रथेन देवो याति भुवनानि पशयन् ॐ घृणिः सूर्याय नमः ॐ ह्रां ह्रीं ह्रौं सः सूर्याय सहस्रकिरणाय नमः शत्रुनाशाय ॐ ह्रीं ह्रीं सूर्याय नमः ॐ कृष्णेन रजसा वर्तमानो निवेशयन्नामृतं मर्त्यं च हिरण्येन सविता रथेन देवो याति भुवनानि पशयन् ॐ घृणिः सूर्याय नमः ॐ ह्रां ह्रीं ह्रौं सः सूर्याय सहस्रकिरणाय नमः शत्रुनाशाय ॐ ह्रीं ह्रीं सूर्याय नमः ॐ कृष्णेन रजसा वर्तमानो निवेशयन्नामृतं मर्त्यं च हिरण्येन सविता रथेन देवो याति भुवनानि पशयन् ॐ घृणिः सूर्याय नमः ॐ ह्रां ह्रीं ह्रौं सः सूर्याय सहस्रकिरणाय नमः शत्रुनाशाय ॐ ह्रीं ह्रीं सूर्याय नमः
ॐ आकृष्णेन रजसा वर्तमानो निवेशयन्नामृतं मर्त्यं च हिरण्येन सविता रथेन देवो याति भुवनानि पशयन् ॐ घृणिः सूर्याय नमः ॐ ह्रां ह्रीं ह्रौं सः सूर्याय सहस्रकिरणाय नमः शत्रुनाशाय ॐ ह्रीं ह्रीं सूर्याय नमः ॐ आकृष्णेन रजसा वर्तमानो निवेशयन्नामृतं मर्त्यं च हिरण्येन सविता रथेन देवो याति भुवनानि पशयन् ॐ घृणिः सूर्याय नमः ॐ ह्रां ह्रीं ह्रौं सः सूर्याय सहस्रकिरणाय नमः शत्रुनाशाय ॐ ह्रीं ह्रीं सूर्याय नमः ॐ आकृष्णेन रजसा वर्तमानो निवेशयन्नामृतं मर्त्यं च हिरण्येन सविता रथेन देवो याति भुवनानि पशयन् ॐ घृणिः सूर्याय नमः ॐ ह्रां ह्रीं ह्रौं सः सूर्याय सहस्रकिरणाय नमः शत्रुनाशाय ॐ ह्रीं ह्रीं सूर्याय नमः ॐ आकृष्णेन रजसा वर्तमानो निवेशयन्नामृतं मर्त्यं च हिरण्येन सविता रथेन देवो याति भुवनानि पशयन् ॐ घृणिः सूर्याय नमः ॐ ह्रां ह्रीं ह्रौं सः सूर्याय सहस्रकिरणाय नमः शत्रुनाशाय ॐ ह्रीं ह्रीं सूर्याय नमः ॐ आकृष्णेन रजसा वर्तमानो निवेशयन्नामृतं मर्त्यं च हिरण्येन सविता रथेन देवो याति भुवनानि पशयन् ॐ घृणिः सूर्याय नमः ॐ ह्रां ह्रीं ह्रौं सः सूर्याय सहस्रकिरणाय नमः शत्रुनाशाय ॐ ह्रीं ह्रीं सूर्याय नमः ॐ आकृष्णेन रजसा वर्तमानो निवेशयन्नामृतं मर्त्यं च हिरण्येन सविता रथेन देवो याति भुवनानि पशयन् ॐ घृणिः सूर्याय नमः ॐ ह्रां ह्रीं ह्रौं सः सूर्याय सहस्रकिरणाय नमः शत्रुनाशाय ॐ ह्रीं ह्रीं सूर्याय नमः ॐ आकृष्णेन रजसा वर्तमानो निवेशयन्नामृतं मर्त्यं च हिरण्येन सविता रथेन देवो याति भुवनानि पशयन् ॐ घृणिः सूर्याय नमः ॐ ह्रां ह्रीं ह्रौं सः सूर्याय सहस्रकिरणाय नमः शत्रुनाशाय ॐ ह्रीं ह्रीं सूर्याय नमः ॐ आकृष्णेन रजसा वर्तमानो निवेशयन्नामृतं मर्त्यं च हिरण्येन सविता रथेन देवो याति भुवनानि पशयन् ॐ घृणिः सूर्याय नमः ॐ ह्रां ह्रीं ह्रौं सः सूर्याय सहस्रकिरणाय नमः शत्रुनाशाय ॐ ह्रीं ह्रीं सूर्याय नमः ॐ आकृष्णेन रजसा वर्तमानो निवेशयन्नामृतं मर्त्यं च हिरण्येन सविता रथेन देवो याति भुवनानि पशयन् ॐ घृणिः सूर्याय नमः ॐ ह्रां ह्रीं ह्रौं सः सूर्याय सहस्रकिरणाय नमः शत्रुनाशाय ॐ ह्रीं ह्रीं सूर्याय नमः
ॐ आकृष्णेन रजसा वर्तमानो निवेशयन्नमृतं मर्त्यं च हिरण्येन सविता रथेन देवो याति भुवनानि पशयन् ॐ घृणे सूर्याय नमः ॐ ह्रां ह्रीं ह्रौं सः सूर्याय सहस्रकिरणाय नमः शत्रुनाशाय ॐ ह्रीं ह्रीं सूर्याय नमः ॐ आकृष्णेन रजसा वर्तमानो निवेशयन्नमृतं मर्त्यं च हिरण्येन सविता रथेन देवो याति भुवनानि पशयन् ॐ घृणे सूर्याय नमः ॐ ह्रां ह्रीं ह्रौं सः सूर्याय सहस्रकिरणाय नमः शत्रुनाशाय ॐ ह्रीं ह्रीं सूर्याय नमः। अगर आप इस वीडियो से संतुष्ट हैं और आपको ये वीडियो लाभप्रद लगा हो तो वीडियो को लाइक करें, दोस्तों को शेयर करें और चैनल को सब्सक्राइब करके दरबार की घंटी जरूर बजा दें भक्तों, ताकि आपके जीवन को सुखमय बनाने वाली नोटिफिकेशन सबसे पहले आप तक पहुंचे। धैर्य रखें और सही कर्म करते हुए सूर्यदेव पर भरोसा रखें। सूर्यदेव आपके जीवन से सभी शत्रुओं को शीघ्र दूर करके आपकी सभी मनोकामनाओं की पूर्ति जरूर करेंगे भक्तों।